ఇది ఒక ఓం దేవో శాంతి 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 సమా శాంతి ధర్మ శాంతి సర్వే సుఖినా శాంతిర్భవంతు. అమృత रोशन लेबन काटे एकले. శాంతి. कति काट्यो कि काट्यो जसो काटन छ यार त्यो तँलाई चाहिँ कति बजी। ఓం లంబోదరం పరమసుందరైకదంతం రక్తాంతినయనం పరమ పవిత్రం ఉజ్వలకాంతకాంతం खुब्लाले बुझ्छ नि अहिले। दीपो ज्योति परम परमादीपो मुलो हटाउनु पर्यो। दीपो मे हरतु पापं पूजा दीपं म त भुट्दैन। कर्मशास्त्रिण्यै नमः। ध्यानं समर्पयामि। नव शम्भवाय जमाय भवाय नव शङ्कराय जमाश्वराय नव शिवाय शिवाय नमः। कुल देवताभ्यो नमः। ग्रामवासी देवताभ्यो नमः। थानवासी देवताभ्यो नमः। ॐ देवताभ्य पितृभ्य च महायोगिभ्यैव च नमः सदाय स्वाय नित्यमेव नमो नमः। पितृमातृस्वरूपेभ्यो अनि तमले ल हटायो कसै। भवाय नमः भवाय नमः शङ्कराय महेश्वराय नमः शिवाय शिवरूपाय शिवभ्यो नमः। ध्यानं समर्पयामि। ॐ नमः शम्भवाय जमय भवाय नमः शङ्कराय महेश्वराय नमः शिवाय शिवरूपाय पातनैराजगाजनैराजोग्रा भीमराजभ्यो नमः। ध्यानं समर्पयामि। सिद्धनाथ वैजनाथ कल्पट देवताभ्यो नमः। जगदम्बा माता भगवतीभ्यो नमः। ॐ कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितं परमामध्यमात्मा कलश देवताभ्यो नमः। ध्यानं समर्पयामि। सूर्यं शौरिमथेन्दरुच्चपदवीं सन्मङ्गलो मङ्गल सद्बुद्धि सबुधो गुरु सुकृतं शुभ्रं शुभं शनि आदित्यादि नवग्रह देवेभ्यो नमः। अत्र नमः। अत्रं समर्पयामि। गन्धे नमः। श्रीखण्डचन्दनं समर्पयामि। गन्धान्ते भूमि तन्ते देव सवितु यज्ञं प्राहुर्बृहस्पति कर्मणे तेन यज्ञम् तेन मामवः। नव शम्भवाय च मय भवाय च नव शङ्कराय च महेश्वराय नव शिवाय च शिवरूपाय जय इष्टकुलदेवता केदारनाथ नैराज दोगरा भीमराज वामनियमाभ्यो नमः। ध्यानं समर्पयामि। ॐ नमः शम्भवाय मय भवाय नमः शङ्कराय च महेश्वराय नमः शिवाय शिवकराय च ग्रामवास देवता सिद्धनाथ वैजनाथ कल्पठे जगदम्बा माता भगवतीभ्यो नमः। अत्रं समर्पयामि। अत्र नमः। गन्धं समर्पयामि। गन्धे नमः। एतन्ते देव सवितु यज्ञं प्राहुर्बृहस्पति कर्मणे तेन यज्ञमव तेन यज्ञवतं तेन मामव। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामवासी देवताभ्यो नमः। थानवासी देवताभ्यो नमः। जगदम्बा माता भगवतीभ्यो नमः। जय भगवान रक्षा करते यार।